हरिः ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य षोडशं दिनम्। द्वितीयाध्यायस्य तृतीयः श्लोकः। क्लैब्यं मास्मगमपार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अत्र पदच्छेदः। क्लैब्यं मास्मगमः पार्थ न एतत् त्वयि उपपद्यते। क्षुद्रं हृदयदौर्बल्यं त्यक्त्वा उत्तिष्ठ परन्तप। तत्र क्लैब्यम् अनुस्वारसन्धिः, न एतत् तत्र वृद्धिसन्धिः, पुनः त्वयि उपपद्यते तत्र यणादेशसन्धिः, क्षुद्रम् इत्यत्र अनुस्वारसन्धिः, पुनः त्यक्त्वोत्तिष्ठ तत्र गुणसन्धिः। अत्र पदपरिचयं पश्यामः। तत्र क्लैब्यम् एतत्तु क्लीबभावः इत्यस्मिन् अर्थे तत्र तद्धितप्रयोगः क्लैब्यशब्दः। अत्र क्लीबभावः इति अर्थः। तथैव हृदयदौर्बल्यम् इत्यत्र हृदयस्य दौर्बल्यम्, अत्र पुनः दौर्बल्यशब्दः अपि तद्धितान्तशब्दः एव। दुर्बलस्य भावः इति दौर्बल्यम्, हृदयस्य दौर्बल्यम्, द वीक्नेस् आफ् हार्ट्। अत्र मनसः दुर्बलता इति अर्थः। त्यक्त्वा उत्तिष्ठ परन्तप। सो अन्ये शब्दाः सरलशब्दाः एव। अस्तु, अत्र अन्वयं पश्यामश्चेत् अत्र पार्थ इति सम्बोधनारूपम्। अतः हे पार्थ। अत्र पुनः वाक्यत्रयं वर्तते वस्तुतः। अत्र ईदृशम् इति अध्याहारः। क्लैब्यं मास्मगमः। अत्र मास्मगमः इत्यत्र मा इति अव्ययम्, पुनः स्मा इत्यपि अव्ययम्, गमः इत्येतत् पुनः लुङ् लकार रूपम्। अगमः इति रूपम्, अडागमः तत्र भवति। अत्र अद्यतनभूतकालार्थे लुङ् लकारः भवति। अतः अगमः इत्येतत्तु मध्यमपुरुष एकवचनान्तं रूपम्। त्वम् अगमः नाम त्वं गतवान् इति अर्थः। वस्तुतः तद् भूतकालार्थे भवति। तत्र पुनः मा इति अव्ययप्रयोगेन तत्र लिङ् लकारार्थः अपि तत्र उच्यते। इत्युक्ते आज्ञार्थे अपि सः लकारः प्रयुज्यते मा शब्देन अथवा मा अव्ययेन। अतः मा गमः, अत्र मा अगमः, परन्तु यत्र मा इति शब्दः लङ् लकारेण वा लुङ् लकारेण वा भवति तदानीम् अडागमः न भवति। अयं व्याकरणविशेषः। अत्र वस्तुतः लङ् लुङ् लृङ् एतेषु त्रिषु लकारेषु अडागमः भवति। पुनः यत्र एषु लकारेषु माङ् योगः भवति, अत्र माङ् इति अव्ययम्, माङ् योगः यत्र भवति तत्र अडागमः न भवति इति नियमः। अतः माङ् प्लस् लङ् लकारः वा लुङ् लकारः वा भवति चेत् तदानीम् अडागमः न भवति। अत्र मा प्लस् लुङ् लकारः अगमः इति अस्ति, अतः अडागमः न भवति, अतः मा गमः इति। पुनः स्मा इति प्रयोगः तत्र मा इत्यनेन भवितुम् अर्हति। अत्र स्मा इत्यपि अव्ययमेव, तत् स्मा इति अव्ययं माङ् इत्यनेन भवितुम् अर्हति। वस्तुतः माङ् एतत् लङ् लकारे तथा लुङ् लकारे भवति। माङ् प्लस् स्मा इत्ययं प्रयोगः तु केवलं लुङ् लकारे एव भवति. So sma can come only in the lung lakara. So here ma plus sma plus agamaha, पुनः माङ् योगेन तत्र अडागमः न भवति, अतः मा स्म गमः। अत्र पुनः माङ् योगेन तत्र निषेधः उच्यते, इत्युक्ते आज्ञार्थे निषेधः। वस्तुतः भूतकालार्थः, परन्तु माङ् योगेन आज्ञार्थः भवति, आज्ञार्थे निषेधः भवति। अतः मा स्म गमः इत्यनेन मा गच्छतु इति अर्थः तत्र गम्यते।
सो मा गच्छतु मा गच्छ अत्र मध्यमपुरुषे मा गच्छ इति अर्थः। अत्र पुनः क्लैब्यं मा गच्छ इत्यनेन पुनः क्लीबभावं मा गच्छ। अत्र मा गच्छ इत्यनेन गम् धातोः अत्र गत्यर्थत्वं नास्ति, अत्र प्राप्त्यर्थत्वं भवति। अतः मा प्राप्नुहि इति तत्र अर्थः। अतः क्लैब्यं मा प्राप्नुहि इति अर्थः। So don't get the kliba subhava इति अर्थः। So don't attain or don't get kliba subhavam. So तथा अर्थः भवति। So क्लैब्यं मा प्राप्नुयुः क्षम्यतां प्राप्नुहि इति तत्र अर्थः। पुनः ईदृशम् इति एतत्तु अध्याहारः। ईदृशं क्लैब्यं मा प्राप्नुहि इति तत्र सम्पूर्णवाक्यं भवति। ईदृशं नाम कीदृशं? पूर्वं तेन उक्तं खलु, अहं युद्धं कर्तुं न इच्छामि तथा उक्तवान्। तादृश क्लीब स्वभावं त्यजतु इति तत्र अर्थः वस्तुतः। अग्रिमं वाक्यं पश्यामः चेत् न उपपद्यते इति क्रियापदम्। अत्र क्रियापदं तु अगमः इति क्रियापदं पूर्वस्मिन् वाक्ये। अस्मिन् वाक्ये उपपद्यते इति क्रियापदं। निषेधः अपि वर्तते, न उपपद्यते इति। पुनः त्वयि एतत् न उपपद्यते। उपपद्यते इत्यस्य कर्तृपदं तु एतत्। अतः एतत् न उपपद्यते। उपपद्यते इत्यस्य अर्थः न युज्यते इति अर्थः, अथवा न सङ्गच्छते इति अर्थः। अतः त्वयि एतत् न उपपद्यते इत्यनेन दिस् इस् नाट् फिट्, दिस् डजन्ट् फिट् वेल् वित् यू। सो तथा अर्थः भवति। एतत् न त्वयि एतत् न सम्यक् युज्यते इति अर्थः। किं सम्यक् न युज्यते? अत्र क्लैब्यं सम्यक् न युज्यते अथवा एतत् चिन्तनं सम्यक् न। अत्र पूर्वं कश्मलम् इति उक्तम्। अत्र कश्मलशब्देन पुनः मोहः इत्यपि उक्तम्। अतः अयं मोहः त्वयि न युज्यते अथवा एतत् क्लैब्यं त्वयि न युज्यते इति अर्थः अत्र। पुनः परन्तप, अत्र पुनः सम्बोधना। क्षुद्रम्, अत्र उत्तिष्ठ इति क्रियापदं तृतीयवाक्यस्य। उत्तिष्ठ। क्षुद्रं हृदयदौर्बल्यं त्यक्त्वा उत्तिष्ठ। सरलमेव वाक्यमेतत्। अत्र हृदयदौर्बल्यं, लीव् दि वीक् हार्ट्, यु बिकम् स्ट्राङ्ग् एण्ड् गेट् अप्। सो तथा अर्थः भवति। सो हृदयदौर्बल्यं त्यक्त्वा उत्तिष्ठ। अत्र क्षुद्रं नाम अत्र कश्मलम् इत्यस्मिन् अर्थे भवति, मलिनम् इत्यस्मिन् अर्थे भवति, पुनः तुच्छम् इत्यस्मिन् अर्थे भवति, अथवा लघुता इत्यस्मिन् अर्थे अपि क्षुद्रशब्दः भवति। So the meanness is the meaning of kshudra. The low or meanness is the meaning of kshudra शब्दः। अत्र क्षुद्रम् इत्यनेन किं ज्ञायते? न केवलं क्षुद्रं त्यक्त्वा इति न, एतत्तु हृदयदौर्बल्यस्य विशेषणं भवति वस्तुतः। क्षुद्रं हृदयदौर्बल्यं त्यक्त्वा इत्यत्र क्षुद्रकारणं हृदयदौर्बल्यं त्यक्त्वा उत्तिष्ठ। अत्र क्षुद्रकारणम् इत्यस्मिन् अर्थे क्षुद्रशब्दः अत्र। सो द हृदयदौर्बल्यं विच् लीड्स् टु मीन्नेस्, सो लीव् दट् अण्ड् गेट् अप्। सो तथा अर्थः अत्र भवति। अत्र पुनः परन्तप इति शब्दप्रयोगेन अत्र परं तापयति इति परन्तपः। अत्र परम् इत्यनेन अर्थद्वयं भवति। अन्यान् तापयति इति न अर्थः। अत्र परशब्देन अन्यः इत्यपि अर्थः, सः अर्थः न भवति। अत्र परशब्देन शत्रुः इति अर्थः कश्चन विद्यते। अत्र शत्रुः इत्यपि अर्थः तत् परशब्दस्य भवति। सो परन्तपः इत्यनेन शत्रुं तापयति इत्यस्मिन् अर्थे परन्तपशब्दः। अतः उत्थाय शत्रुं तापय इति बोधयितुं तत्र परन्तपशब्दः तत्र उक्तः। अयमेकः भागः। अतः सरलः अर्थः अवगतः। हे पार्थ, ईदृशं क्लैब्यं मा प्राप्नुहि, एतत् त्वयि न सम्यक् युज्यते, अतः एतत् सर्वं त्यक्त्वा उत्तिष्ठ। उत्तिष्ठ नाम युद्धार्थं सिद्धः भव इति अर्थः। पुनः अत्र सूक्ष्मविषयान् पश्यामः। अत्र त्वयि एतत् न युज्यते चेत् तर्हि त्वं कीदृशः इति पृच्छामश्चेत्, अर्जुनः कीदृशः इति पृच्छामश्चेत्,
अत्र हे पार्थ इति बोधनेन पृथा तनय्य इत्युक्ते पृथया पृथा नाम तत्र कुन्तिः कुन्त्या देवप्रसादलब्धः अर्जुनः अत्र देवप्रसादेन अर्जुनः प्राप्तः अत्र वरेण प्राप्तः इति काचित् कथा विद्यते तादृशदेवप्रसादेन प्राप्तः अर्जुनः भवान् त्वयि एतत् न युज्यते तथा सूचयितुं तत्र पार्थशब्दः इति अत्र दृश्यते अतः तथैव अग्रे अपि उच्यते त्वयि अर्जुने इत्युक्ते साक्षात् महेश्वरेणापि सः कृताहवे इत्युक्ते युद्धं कृतवान् भवान् तादृशः धैर्यवान् भवान् अस्ति इत्युक्ते साहसवान् अस्ति अतः त्वयि एतत् क्लैब्यं न युज्यते तत् सूचयितुम् अत्र व्याख्यानेषु तथा दृश्यते कारणद्वयं दृश्यते त्वयि न युज्यते तर्हि कीदृशः अर्जुनः तस्मिन् किमर्थम् एतत् न युज्यते चेत् तत्र एकं तु पार्थशब्देन तत्र पृथया देवप्रसादेन प्राप्तः अर्जुनः भवान् तथैव भवान् साक्षात् महेश्वरेणापि युद्धं कृतवान् अतः तादृशे धैर्यवती अर्जुने एतत् क्लैब्यं न युज्यते इति अत्र भावः अतः एतत् क्षुद्रं हृदयदौर्बल्यं त्यक्त्वा उत्तिष्ठ इति तत्र उच्यते नमस्कारः महोदय द्वितीयव्याख्यानं साक्षात् महेश्वरानपि पुनः वदति वा महोदय कृपया तदेव साक्षात् महेश्वरेणापि सह भवान् युद्धं कृतवान् अतः महेश्वरेण सह युद्धं कृतं खलु अर्जुनः आम् आम् पाशुपतास्त्रप्राप्त्यर्थम् पाशुपतार्थम् अस्तु अस्त्रप्राप्त्यर्थम् तादृशवीरः अस्ति भवान् तर्हि त्वयि एतत् न युज्यते इति अत्र भावः अस्तु महोदय धन्यवादः नमस्कारः महोदय नमस्कारः क्लैब्यम् इत्यत्रापि दुर्बलत्वम् इति वक्तुं शक्नुमः वा यस्य धैर्यं किमपि नास्ति धैर्यं नास्ति इत्येव तत्र अर्थः क्लीबम् इत्यनेन अतः तथैव अत्र पुंस्त्वं नास्ति इति अर्थः तत्र वस्तुतः पुंस्त्वं नास्ति इति धैर्यं नास्ति इति तत्र भावः पुनः तत्र केचित् तत्र वदन्ति पूर्वं विराटदेशे एते आसन् तत्र एषः क्लैब्यत्वेन आसीत् खलु बृहन्नलय तादृशभावम् अत्र पुनः न प्रकटीकरोति इत्यपि तत्र भावः विद्यते कश्चित् तत्रैव समाप्तम् इदानीं पुनः उत्थाय युद्धं करोति इति अत्र कश्चन भावः अपि अत्र विद्यते धन्यवादः अस्तु एतत् श्लोकद्वयमेव वदति अत्र एकं स्मर्तव्यम् एतेन यद् उक्तं श्लोकद्वयं तत्र सामान्य उपदेशः यथा मित्रं वदति तथैव श्रीकृष्णः अपि अत्र वदति अत्र उपदेशः अत्र आत्मोपदेशः न कोऽपि विद्यते इति अत्र भावः ततः परम् अर्जुनः पुनः 5 श्लोकान् वदति 5 श्लोकान् उक्त्वा ततः परं कृष्णस्य उपदेशः भवति अत्र यद्यपि वयं पश्यामः 5 श्लोकान् पश्यामः तत्र विषयः तु प्रथमाध्याये यदुक्तं तदेव अस्ति इति भासते परन्तु अत्र कश्चन विषयः अग्रे विद्यते इति कारणेन तदेकवारं यदा वयं पठामः तदानीम् अवगच्छामः that's all for today. Thank you all for watching this video online. If you have any comments or feedback, you can post them in the comment section below. So there is a specific feedback form for this course. I strongly recommend you fill up that feedback form so I can get right feedback. You can also suggest any change needed in the feedback. And thank you all for watching this video online. Let us meet in the next session. Dhanyavadaha.